चरकसंहिता सूत्रस्थानम् 19 अष्टोदरीयः। अथातोऽष्टोदरीयमध्यायं व्याख्यास्यामः इति स्मः भगवान् आत्रेयः। इह खलु अष्टावुदराणि अष्टौ मूत्राघाताः अष्टौ क्षीरदोषाः अष्टौ रेतोदोषाः सप्तकुष्ठानि सप्तपीडकाः सप्तविसर्पाः षडतिसाराः षडुदावर्ताः पञ्चगुल्माः पञ्चप्लीहदोषाः पञ्चकासाः पञ्चश्वासाः पञ्चहिक्काः पञ्चतृष्णाः पञ्चच्छर्दयः पञ्चभक्तस्यानशनस्थानानि पञ्चशिरोरोगाः पञ्चहृद्रोगाः पञ्चपाण्डुरोगाः पञ्चोन्मादाः चत्वारोपस्माराः चत्वारोक्षिरोगाः चत्वारः कर्णरोगाः चत्वारः प्रतिश्यायाः चत्वारो मुखरोगाः चत्वारो ग्रहणीदोषाः चत्वारो मदाः चत्वारो मूर्च्छायाः चत्वारः शोषाः चत्वारि क्लैब्यानि त्रयः शोफाः त्रीणि किलासानि त्रिविधं लोहितपित्तं द्वौ ज्वरौ द्वौ व्रणौ द्वावायामौ द्वे गृध्रस्यौ द्वे कामले द्विविधमामं द्विविधं वातरक्तं द्विविधान्यर्शांसि एक ऊरुस्तम्भः एकः सन्न्यासः एको महागदः 20 कृमिजातयः 20 प्रमेहाः 20 योनिव्यापदः इत्यष्टचत्वारिंशद् रोगाधिकरणान्यस्मिन् संग्रहे समुद्दिष्टानि। एतानि यथोद्देशमभिनिर्देक्ष्यामः। अष्टावुदराणीति वातपित्तकफसन्निपात प्लीहबद्धच्छिद्रदकोदराणि अष्टौ मूत्राघाता इति वातपित्तकफसन्निपाताश्मरी शर्करा शुक्रशोणितजाः अष्टौ क्षीरदोषा इति वैवर्ण्यं वैगन्ध्यं वैरस्यं पैच्छिल्यं फेनसङ्घातो रौक्ष्यं गौरवमतिस्नेहश्च अष्टौ रेतोदोषा इति तनु शुष्कं फेनिलमश्वेतं पूत्यतिपिच्चिलमन्यधातूपहितमवसादि च सप्तकुष्ठानीति कपालोदुम्बरमण्डलर्श्च जिह्व पुण्डरीकसिद्मकाकणानि सप्तपीडका इति शराविका कच्छपिका जालिनी सर्षप्यलजी विनता विद्रधी च सप्तविसर्पा इति वातपित्तकफाग्निकर्दमकग्रन्थिसन्निपाताख्याः षडतिसारा इति वातपित्तकफसन्निपातभयशोकजाः षडुदावर्ता इति वातमूत्रपुरीषशुक्रच्छर्दिक्षवथुजाः पञ्चगुल्मा इति वातपित्तकफसन्निपातशोणितजाः पञ्चप्लीहदोषा इति गुल्मैर्व्याख्याताः पञ्चकासा इति वातपित्तकफक्षतक्षयजाः पञ्चश्वासा इति महोर्ध्वच्छिन्नतमकक्षुद्राः पञ्चहिक्का इति महती गम्भीरा व्यपेता क्षुद्रान्नजा च पञ्चतृष्णा इति वातपित्तामक्षयोपसर्गात्मिकाः पञ्चच्छर्दय इति द्विष्टार्थसंयोगजा वातपित्तकफसन्निपातोद्रेकोत्थाश्च पञ्चभक्तस्यानशनस्थानानीति वातपित्तकफसन्निपातद्वेषाः पञ्चशिरोरोगा इति पूर्वोद्देशमभिसमस्य वातपित्तकफसन्निपातक्रिमिजाः पञ्चहृद्रोगा इति शिरोरोगैर्व्याख्याताः पञ्चपाण्डुरोगा इति वातपित्तकफसन्निपातमृद्भक्षणजाः पञ्चोन्मादा इति वातपित्तकफसन्निपातागन्तुनिमित्ताः चत्वारोपस्मारा इति वातपित्तकफसन्निपातनिमित्ताः चत्वारोक्षिरोगाश्चत्वारः कर्णरोगाश्चत्वारः प्रतिश्यायाश्चत्वारो मुखरोगाश्चत्वारो
ग्रहणीदोषाश्चत्वारो मदाश्चत्वारो मूर्च्छाया इत्यपस्मारैर्व्याख्याताः। चत्वारः शोषा इति साहससन्धारणक्षयविषमाशनजाः। चत्वारि क्लैब्यानीति बीजोपघाताध्वजभङ्गाज्जरायाः शुक्रक्षयाच्च। त्रयः शोथा इति वातपित्तश्लेष्मनिमित्ताः। त्रीणि किलासानीति रक्तताम्रशुक्लानि। त्रिविधं लोहितपित्तमिति ऊर्ध्वभागमधोभागमुभयभागञ्च। द्वौ ज्वराविति उष्णाभिप्रायः शीतसमुत्थश्च शीताभिप्रायश्चोष्णसमुत्थः। द्वौ व्रणाविति निजश्चागन्तुजश्च द्वावायामाविति बाह्यश्चाभ्यन्तरश्च। द्वे गृध्रस्याविति वाताद्वातकफाच्च। द्वे कामले इति कोष्ठाश्रया शाखाश्रया च। द्विविधमाममिति अलसको विसूचिका च। द्विविधं वातरक्तमिति गम्भीरमुत्तानै च। द्विविधान्यर्शांसीति शुष्काण्यार्द्राणि च। एक ऊरुस्तम्भ इति आमत्रिदोषसमुत्थः। एकः सन्न्यास इति त्रिदोषात्मको मनः शरीराधिष्ठानः। एको महागद इति अतत्वाभिनिवेशः। 20 कृमिजातय इति यूका पिपीलिकाश्चेति द्विविधा बहिर्मलजाः। केशादा लोमादा लोमद्वीपाः सौरसा औदुम्बरा जन्तुमातरश्चेति 6 शोणितजाः। अन्त्रादा उदरावेष्टा हृदयादाश्चुरवो दर्भपुष्पाः सौगन्धिका महागुदाश्चेति 7 कफजाः। ककेरुका मकेरुका लेलिहाः सशूलकाः सौसुरादाश्चेति 5 पुरीषजाः। 20 प्रमेहा इत्युदकमेहश्चेक्षुबालिकारसमेहश्च सान्द्रमेहश्च सान्द्रप्रसादमेहश्च शुक्लमेहश्च शुक्रमेहश्च शीतमेहश्च शनैर्मेहश्च सिकतामेहश्च लालामेहश्चेति 10 श्लेष्मनिमित्ताः। क्षारमेहश्च कालमेहश्च नीलमेहश्च लोहितमेहश्च मैजिष्ठामेहश्च हरिद्रामेहश्चेति 6 पित्तनिमित्ताः। वसामेहश्च मज्जामेहश्च हस्तिमेहश्च मधुमेहश्चेति 4 वातनिमित्ताः इति 20 प्रमेहाः। 20 योनिव्यापद इति वातिकी पैत्तिकी श्लेष्मिकी सान्निपातिकी चेति 4 दोषजाः। दोषदूष संसर्गप्रकृतिनिर्देशैरवशिष्टाः 16 निर्दिश्यन्ते। तद्यथा रक्तयोनिश्चारजस्का च अचरणा च अतिचरणा च प्राक्चरणा च उपप्लुता च परिप्लुता च उदावर्तिनी च कर्णिनी च पुत्रग्नी च अन्तर्मुखी च सूचीमुखी च शुष्का च वामिनी च षण्ढयोनिश्च महायोनिश्चेति 20 योनिव्यापदो भवन्ति। केवलश्चायमुद्देशो यथोद्देशमभिनिर्दिष्टो भवति। सर्व एव निजाविकारा नान्यत्र वातपित्तकफेभ्यो निर्वर्तन्ते। यथा हि शकुनिः सर्वं दिवसमपि परिपतन् स्वाइच्छायान्नातिवर्तते तथा स्वधातुवैषम्यनिमित्ताः सर्वे विकारा वातपित्तकफान्नातिवर्तन्ते। वातपित्तश्लेष्मणां पुनः स्थानसंस्थानप्रकृतिविशेषानभिसमीक्ष्य तदात्मकानपि च सर्वविकारान् स्थानेवोपदिशन्ति बुद्धिमन्तः। भवतश्चात्र स्वधातुवैषम्यनिमित्तजाये विकारसङ्घा बहवः शरीरे न ते पृथक् पित्तकफानिलेभ्य आगन्तवस्त्वेव ततो विशिष्टाः। आगन्तुरन्वेति निजं विकारं निजस्तथागन्तुमपि प्रवृद्धः तत्रानुबन्धं प्रकृतिं च सम्यक् ज्ञात्वा ततः कर्म समारभेत। तत्र श्लोकौ विंशकाश्चैककाश्चैव त्रिकाश्चोक्तास्त्रयस्त्रयः द्विकाश्चाष्टौ चतुष्काश्च 10
द्वादशपञ्चकाः चत्वारश्चाष्टका वर्गाः षट्कौ द्वौ सप्तकास्त्रयः अष्टोदरीये रोगाणां रोगाध्याये प्रकाशिताः इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थानेष्टोदरीयो नाम ऊनविंशोऽध्यायः।